तृतीयस्कन्धः अथ 18 18th chapter। मैत्रेय उवाच तदेव माकर्ण्य जनेश भाषितम् महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् रसातलं निर्विविशे त्वरान्वितः ददर्श तत्र विजितं धराधरम् प्रोनीयमानो अनिमग्रदंष्ट्रया मुष्टन्तमक्ष्णा स्वरुचोरुणश्रिया जहास चाहो वन गोचरो मृगः आहैनमे ह्यक्यमहीन् विमुञ्चनो असौकसा विश्वसृजेयमर्पिता न स्वस्ति यास्यस्य नया ममीक्षतः पुरादमासादित सुकराकृते त्वं सपत्नीरभवाय किं वृतो यो मायया हन्त्यसुरान् परोक्षजिते त्वां योगमाया बलमल्पपौरुषम् संस्थाप्य मूढः प्रमृजे सुहृच्छुचः त्वयि संस्थिते गदया शीर्णशीर्षणि अस्मद्भुजच्युतयाये च तुभ्यम् बलिं हरन् त्रिशयो ये च देवाः स्वयं
स्वयं सर्वे न भविष्यन्ति अमूलाः ततुद्यमानोरिदुरुक्ततोमरैः दंष्ट्राग्रगां गामुपलक्ष्य भीताम् तोदं मृषन्निरगालम्बुमध्यात् ग्राहाहतः सकरणे करेणुर्यथेबः ग्राहाहतः सकरेणुर्यथेबः तं निस्सरन्तं सलिलादनुद्धृतः हिरण्यकेशोद्विरदं यथा जशः करालदं शोषनिस्वनो ब्रवीत् गदह्रियां किं त्वसतां विगर्हितम् सगामुदस्तात् सलिलस्य गोचरे इन्यस्य दस्यामददात् स्वसत्त्वम् अभिष्टुतो विश्वसृजाः प्रसूनैः आपूर्यमानो विबुधैः पश्यतो रेः परानुशक्तं तपनीयोपकल्पम् महागदं काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तेः प्रचण्डमन्युः प्रहसन्तं बभाषे श्रीभगवानुवाच
सत्यं वयं भोवन गोचरा मृगा विश्वद्विधान् मृगैर्ग्राम सिंहान् न मृत्युपाशैः परिमुक्तस्य वीरा प्रतिमुक्तस्य वीरा विकथनं तव गृह्णन्त्य भद्रा एते वयं न्यासहरारसौकसा गतक्रियो गदया द्रावितास्ते तिष्ठामहेतापि कथञ्चिदाजौ तेयं क्वयामो बलिनोत्पाद्य वैरम् त्वं भद्रथानां किल यूथपाधिपो घटस्वनोत्स्वस्तय आश्वनूहः संस्थाप्य चास्मान् प्रमृजास्तु स्पकानाम् यस्वां प्रतिज्ञां नाति पिबत्य सभ्यः श्री हरये नमः।